येनाक्षरसमाम्नायं महेश्वरात् तस्मै व्याकरणं प्रोक्तं तस्मै पाणिनिये नमः। मोक्षपात् सूत्रकारं च प्रणतस्मिन् त्रयं गुणत्रयं जीरो वयम् अद्यतनवर्गस्य आरम्भं कुर्मः। स्त्रीप्रत्ययप्रकरणे वयं गतदिवसे अनो बहुव्रीहेः इति तावत्पर्यन्तं वयं दृष्टवन्तः न। व्रीहेः इति सूत्रपर्यन्तं वयं गतदिवसे दृष्टवन्तः। ततः वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति तत्र डाबुबाभ्याम् अन्यतरस्याम् इति अग्रिमं सूत्रम्। डाबुबाभ्याम् अन्यतरस्याम् इति अग्रिमं सूत्रम्। तत्र डाप् उभाभ्याम् अन्यतरस्याम् इति तत्र पदच्छेदः। डाप् उभाभ्याम्, डाप् इति प्रथमा एकवचनं, डाप् प्रत्ययविधायकं सूत्रम्, उभाभ्याम् इति पंचमी द्विवचनं, तत्र अन्यतरस्याम् इति सप्तमी एकवचनं। तत्र उभाभ्याम् अन्यतरस्याम् डाप् इति अन्वयः। उभाभ्याम् अन्यतरस्याम् विकल्पेन डाप् इति अस्ति। उभाभ्याम् इत्युक्ते तत्र पूर्वविहितसूत्राभ्याम् इत्यर्थः। तत्र सूत्रद्वयम् एतेन विवक्षितमस्ति। अनो बहुव्रीहेः अनन्तरं मनः इति सूत्रद्वयं। तदेव उभाभ्याम् इत्यस्य आशयः तत्र पूर्वोक्तसूत्राभ्याम् इत्यर्थः। तत्र पूर्वोक्तसूत्राभ्याम् इति वस्तुतः पूर्वसूत्रस्य तु अनुवृत्तिः तु भवितुमर्हति। तेन तत्र अव्यवहित पूर्वस्य अनुवृत्तिः तु सामान्यतया तत्र भवत्येव। केवलं तत्र किमस्ति, मनः इति सूत्रस्य अनुवृत्ति न भवति। तेन कारणेन आचार्यः तत्र उभाभ्याम् इति शब्दस्य प्रयोगं कृतवान्। तत्र वस्तुतः एतस्मिन् विषये भाष्यकारस्य मतं भिन्नमस्ति। भाष्यकारः एतस्य उभाभ्याम् इति पदस्य प्रत्याख्यानं कृतवान् अस्ति। कारणं तत्र स्वरितत्वप्रतिज्ञां कृत्वा तत्र अनुवृत्तिं कर्तुं शक्नोति इति कश्चन नियमः अस्ति। तत्र भवन्तः स्मरन्ति, तत्र किमस्ति, एका परिभाषा अस्ति खलु। का परिभाषा अस्ति? एकयोगनिर्दिष्टानां सहवा प्रवृत्ति सहवा निवृत्ति इति अस्ति। तदनन्तरं क्वचित् एकदेशोऽपि अनुवर्तते इत्यपि अस्ति एका परिभाषा। तत्र स्वरितत्वप्रतिज्ञा इति विषयः प्रतिपादितः अस्ति। भवन्तः ये पठितवन्तः ते स्मरेयुः, अन्ये अनन्तरं पठेयुः। तत्र एवं कश्चन नियमः अस्ति। तस्य अनुसारं तत्र मनः इति तदपि ग्रहीतुं शक्यते। तेन कारणेन महाभाष्ये उभाभ्याम् इत्यस्य प्रत्याख्यानं कृतमस्ति। तस्य आवश्यकता नास्ति इति महाभाष्यकारस्य मतं। परन्तु वयं तु अत्र अस्ति इति विवरणं कृत्वा अग्रे गच्छामः। डाप् उभाभ्याम् अन्यतरस्याम् इति तत्र पदत्रयम्। अन्वयः उभाभ्याम् अन्यतरस्याम् डाप्। उभाभ्याम् इत्यस्य मनः इति सूत्रेण अनो बहुव्रीहेः इति सूत्रेण च विहितम्
यत्किमपि अस्ति तत् इति तत्र एवमस्ति। सूत्रार्थः एवं भवति। डाप् प्रत्ययः भवति उभाभ्यां मन्नन्ताद् प्रातिपदिकाद् अन्नन्ताद् च बहुव्रीहेः विकल्पेन अन्यतरस्याम् इति सूत्रार्थः। अर्थात् मन्नन्ताद् प्रातिपदिकात् पुनः अन्नन्ताद् बहुव्रीहेः च। तत्र एवमेव उक्तमासीत् खलु, मन्नन्ताद् प्रातिपदिकात् तत्र मनः इति सूत्रेण किं विहितमासीत्? ङीप् विहितमासीत्। मन्नन्ताद् न ङीप् इति तत्र निषेधः कृतः आसीत्। तर्हि मन्नन्ताद् प्रातिपदिकात् डाप् भवति इति विकल्पेन डाप् भवति इति एकः विषयः। अन्नन्ताद् बहुव्रीहेः न ङीप् इति तत्र पूर्वमुक्तमासीत्। तर्हि तत्र अन्नन्ताद् बहुव्रीहेः विकल्पेन डाप् भवति इति। एतस्मिन् विषये अहं तस्मिन् दिने प्रतिपादितवान् आसम्। तदा अहम् उक्तवान् डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रविषये अहं किञ्चित् उक्तवान्। तदनन्तरम् अहं तदा उक्तवान् आसम् एतस्य सूत्रस्य विषये अहं यदा सूत्रम् आयाति तदा अहं विवरणं करिष्यामि इति। एतदहं स्मरामि, अहम् उक्तवान् आसम्। तर्हि तत्र एवमस्ति, मन्नन्ताद् प्रातिपदिकात् अनन्तरं पुनः अन्नन्ताद् बहुव्रीहेः च विकल्पेन डाप् भवति इति तस्य सूत्रस्य आशयः। तर्हि उभाभ्याम् इत्यस्य कः अर्थः? पूर्वोक्तसूत्रद्वयं किं किं? मनः अनो बहुव्रीहेः इति सूत्रद्वयोपात्ताभ्यां विषयाभ्याम् इत्यर्थः। तत्र एवं विकल्पेन डाप् प्रत्ययः भवति इति तत्र सूत्रार्थः। तत्र सूत्रार्थः स्पष्टः जातः। तत्र उदाहरणद्वयम् अस्ति। एतद् काशिका उदाहरणं तिष्ठतु, सिद्धान्तकौमुदी। सूत्रद्वयोपात्ताभ्यां डाप् वा स्यात्। तत्र सीमा सीमे सीमानौ इति एकं रूपमस्ति। तत्र दाम एतत् वैकल्पिकमस्ति खलु, दामा दामे इति तत्र एकं रूपमस्ति। तत्र उदाहरणद्वयं दत्तं। तदनन्तरम् अनो बहुव्रीहेः इति तत्रापि एतत् आगतमस्ति, बहुयज्वा इति रूपं तत्र दत्तमस्ति, डाप् भवति इति। तर्हि एवं तत्र विवरणमस्ति। तर्हि प्रथमशब्दः अस्ति सीमन् इति शब्दः। इदानीं सूत्रविवरणं तावत् पर्याप्तम् इति मन्ये। तत्र पश्यतु, सूत्रद्वयोपात्ताभ्यां डाप् वा स्यात् इति उक्तम्। तत्र एवमस्ति, डाप् प्रत्ययः भवति। तत्र डाप् प्रत्ययः भवति चेत् टिलोपः भवति। वयं जानीमः डित्वसमर्थः टेः इति तत्र टिलोपः भवति। डित् अस्ति खलु। तर्हि अत्र किं भवति इत्युक्ते सीमन् इति शब्दः तद् वयं जानीमः। सीमन् इति शब्दः पूर्वमेव अस्माभिः निष्पादितः, तद् इतः पूर्वम् आगतमस्ति इति कृत्वा अहम् इदानीं तस्मिन् विषये विवरणं न करिष्यामि। कारणं तस्मिन् विषये विस्तृतं विवरणम् अस्माभिः कुत्र कृतमस्ति, इतः पूर्वमपि तद् आगतमस्ति। तत्र वयं चर्चां कृतवन्तः। मन् इत्यत्र सीमा सीमानौ इति शिञ्बन्धने इति धातु, एतत् सर्वं विवृतं मया। तेन कारणेन तत्र इदानीं विवरणस्य आवश्यकता नास्ति। तर्हि सीमन् इति शब्दः, सीमन् इति शब्दात् तत्र किं भवति? डाप् प्रत्ययः भवति। वैकल्पिकम् अस्ति, डाप् प्रत्ययः भवति। डाप् प्रत्ययः भवति चेत् डकारस्य इत्संज्ञालोपः भवति तत्र चुटु। तदनन्तरं पुनः पकारस्य हलन्त्यम् इति सूत्रेण अपि लोपः भवति। अत्रापि एतद् भवन्तः जानन्ति, टाप् डाप् चाप् एतेषु त्रिषु प्रत्ययेषु अपि अनुबन्धलोपोत्तरम् आ इत्येव अवशिष्येत। तर्हि तत्र सीमन् इति भवति। सीमन् इति भवति। अनन्तरं प्रथमवारम् आगतम् इति कृत्वा अहं तत्र विवृतवान्। एतत् सीमन् इति भवति। डित्वसामर्थ्यात् तत्र किं भवति? टिलोपः भवति। तद् भवन्तः जानन्ति। यदा डित्वं भवति तत्र डकारः इत् भवति चेत् तत्र किं भवति? तत्र टि संज्ञकस्य लोपः भवति। टिलोपः भवति चेत्
तत्र किं भवति टी इत्युक्ते अन् इत्यस्य लोपः भवति अन् इत्यस्य लोपे सति तत्र किम् अवशिष्येत सी म अनन्तरं आ इति अवशिष्येत तत्र टी टी इति तत्र अन् इति भागः सीमन् इत्यत्र अन् इति टी तस्य लोपः भवति चेत् सीम आ तत्र किं भवति मिलित्वा सीमा इति भवति मिलित्वा भवति तस्मात् सुप्रत्ययस्य तत्र हल्ङ्याभ्यो दीर्घसुतिस्य प्रथम हल् इति सूत्रेण लोपे तत्र सीमा इति सिद्धरूपं भवति इति रूपं सिद्धं भवति तर्हि एवं सीमा सीमे इति तत्र अस्ति तत्र औ प्रत्यये परे तु सीमे इति शब्दः भवति तत्र भवन्तः जानन्ति तत्र हलन्त स्त्रीलिङ्गप्रकरणे सर्वं दत्तमस्ति सीमा औ तत्र शी इति आदेशः भवति सीमे इति भवति एवं रमाशब्द इव तत् सीमा सीमे सीमाः इति चलति तत्र डाप् अभावपक्षे तत्र ङीपु प्रत्ययस्य निषेधः अपि अस्ति उपधा दीर्घः सुलोपः नलोपः सीमा सीमानौ सीमानः इति सिद्धरूपं भवति सीमा सीमानौ सीमानः इति रूपं वयं पूर्वं दृष्टवन्तः कारणं तत्र अनः इति सूत्रस्य सन्दर्भे वयं तद्रूपं दृष्टवन्तः तर्हि सीमा सीमानौ सीमानः इत्यपि रूपमस्ति सीमा सीमे सीमाः इति रमाशब्दवदपि रूपमस्ति तर्हि एवं रूपद्वयं तत्र भवति इति तत्र विषयः एकम् उदाहरणं तत्र समाप्तम् किम् एतत् सीमा सीमे एतद् भिन्नमस्ति तत्तु भिन्नं रूपमस्ति तद् भवन्तः जानन्ति सीमा सीमानौ सीमानः इति तत्र अपरं रूपमस्ति वैकल्पिकमस्ति खलु तेन अपरम् उदाहरणमस्ति दामा दामे इति उदाहरणमस्ति दामन् शब्दः वस्तुतः तत्र किमस्ति दामन् शब्दः आगतः वा आगतमस्ति इति मन्ये आगतं वा पूर्वं न इति मन्ये रैट् न आगतं दामन् इति शब्दः तत्र एवमस्ति डुदान्य तत्र डुदान्य इति तत्र अस्ति डुदान्य इति धातु धान्य धातोः निष्पन्नः शब्दः भवन्तः जानन्ति धान्य धातु दा एतदस्ति डुदान्य दाने इति जुहोत्यादिगणे यः धातुः अस्ति सः अस्ति तत्र विषयः ददाति इति एतत् तस्मादेव दामन् इति शब्दः निष्पद्यते मनिन् प्रत्ययान्तः शब्दः मन् इति भवति मनिन् इति भवति अन्ते औणादिक मन् प्रत्ययः उणादि प्रत्ययः पूर्वदा सीमन् शब्दः इव उणादि प्रत्ययः तत्र किं भवति दामन् इति भवति दामन् दा धातोः मन्नन्त शब्द मन् प्रत्ययः भवति चेत् तत्र किं भवति दामन् इति भवति तस्मात् डाप् प्रत्ययः दामन् इति मूलशब्दः मन्नन्त शब्दस्य अपरम् उदाहरणं तत्र दामन् इति तत्र डाप् प्रत्यये सति दामन् आ इति भवति अन्यत् यथा पूर्वं तत्र टिलोपः भवति आ भवति दामा इति भवति तत्र दामा इति भवति तस्मात् सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घात् इति सूत्रेण लोपे दामा इति रूपं भवति दामा दामानौ दामा दामे दामाः इति रमाशब्दवत् यदा सीमा सीमे सीमाः इव अन्यस्मिन् पक्षे तु दामा दामानौ दामानः इति अपरं रूपम् इति एवं रूपद्वयं तत्र अस्ति दामा इति तत्र कस्यचित् संशयः अस्ति एक संशयनिवारणाय तत्र एक अमरकोशस्य तत्र विवरणं दत्तमस्ति
न पुंसि दाम इति। न पुंसि दाम हिरण्मयं नाम दक्षिणा इति एक वेदे कुत्रचित् एक प्रयोगः अस्ति। हिरण्मयं नाम दक्षिणा इति अस्ति। हिरण्मयं दाम दक्षिणा इति अस्ति। एकक्षणं कुत्रचित् अत्र स्यात्। पश्यतु एतदस्ति हिरण्मयं दाम दक्षिणा इत्यादौ किमस्ति दामन् शब्दस्य नपुंसकलिङ्गे प्रयोगः दृश्यते। दामन् शब्दस्य प्रयोगः कुत्रचित् नपुंसकलिङ्गे उक्तमस्ति हिरण्मयं दाम इति। तर्हि प्रश्नः यदि नपुंसकलिङ्गत्वं निर्दिष्टमस्ति चेत् पुनः अत्र स्त्रीलिङ्गस्य किमर्थं चर्चा इति संशयः इति तत्र विषयः। तर्हि तस्य उत्तरं वदति तत्र किम् अमरकोशं स्वीकृत्य वदति न पुंसि दाम इति अमरकोशे अस्ति। कोशे न पुंसि दाम इत्येव अस्ति। निषिद्धलिङ्गं शेषार्थम् इति अस्ति तत्र नियमः। तत्र न पुंसि इति निषेधः कृतः चेत् तस्य आशयः नाम तत्र नपुंसकलिङ्गे स्त्रीलिङ्गे च तस्य प्रयोगः भवति इति अस्ति। पुल्लिङ्गे न भवति इति उक्तं। पुल्लिङ्गे न भवति इति उक्तं। तत्र पुल्लिङ्गे न भवति इत्यस्य आशयः निषिद्धलिङ्गं शेषार्थं, तर्हि अवशिष्टं सर्वं भवति इत्याशयः। अर्थात् तस्य दाम इति शब्दः पुल्लिङ्गे न इत्युक्ते स्त्रीलिङ्गे नपुंसकलिङ्गे च भवति इति आशयः। तदेव तत्र उक्तं न पुंसि इति। दामन् शब्दः पुंसि न किन्तु स्त्री नपुंसकयोरित्यर्थः इति तस्य आशयः। अत्र परिभाषा अस्ति निषिद्धलिङ्गं शेषार्थम् इति परिभाषितत्वात्। यदा अमरकोशस्य एवमस्ति परिभाषा। अर्थात् तत्र यदि निषेधः क्रियते कस्यचित् तर्हि अवशिष्टं भवति इत्यर्थः। तत्र यदि वदति तत्र किं तत्र स्त्री न स्त्री इत्युक्ते पुल्लिङ्गे नपुंसकलिङ्गे च भवति। न नपुंसके न क्लीबे इति कदाचित् दृश्यते, तर्हि पुल्लिङ्गे स्त्रीलिङ्गे भवति इत्याशयः। एवं तत्र अर्थः स्वीकरणीयः इति तस्य। तदर्थं तत्र न पुंसि दाम इत्यमरः। तदनन्तरं पुनः तदिदानीं मनः इति सूत्रस्य उदाहरणद्वयं तत्र समाप्तम्। अनो बहुव्रीहेः इत्यस्य कृते बहुयज्वा बहुयज्वे इति उदाहरणं तत्र दत्तमस्ति। वयं तस्मिन् विषये अपि वयं जानीमः। बहुयज्वन् इति शब्दमपि वयं गतदिवसे कृतवन्तः। तत्र अनन्त बहुव्रीहि दापुविधानस्य उदाहरणं बहवः यज्वानः यस्याः इति विग्रहे बहुव्रीहि समासः बहुयज्वन् इति नकारान्त शब्दः तत्र ङीपु भवितुम् अर्हति स्म। ऋण्येभ्यो ङीप् इति तस्य निषेधः कृतः अनो बहुव्रीहेः इति सूत्रेण। एतत् सर्वं वयं पूर्वं पठितवन्तः। तर्हि मूलशब्दः बहु किमस्ति यज्वन् बहुयज्वन् इति मूलशब्दः। तस्मात् दापु प्रत्ययः। रैट्। बहु यज्वा न आ इति भवति। रैट्। तर्हि अत्र टिलोपः। टिलोपे सति बहु किं भवति या बहुयज्तु मुद्रणार्थं बहु एवं या ज व इति भवति। रैट् इति भवति खलु। बहु यज्व हा इति अभवत्। रैट्। तदेव मुद्रणार्थं किञ्चित् कष्टमस्ति। एवं सिद्धम् इति प्रातिपदिकं भवति। बहुयज्वा
इति प्रातिपदिकं भवति बहुयज्वा तस्मात् सुप्रत्ययः राइट तर्हि बहु यज्वा इति तत्र बहुयज्वा इति तत्र किं भवति रूपं भवति सिद्धं रूपं भवति बहुयज्वा बहुयज्वे बहुयज्वाः इति तत्र एकं रूपं भवति अपरं रूपं तु तत्र किं भवति तत्पूर्वम् अस्माभिः कृतम् अनो बहुव्रीहेः इति तत्र रूपं तु वयं कृतवन्तः बहुयज्वा बहुयज्वानौ बहुयज्वानः इति रूपं तु वयं गतदिवसे अनो बहुव्रीहेः इत्यस्य सन्दर्भे वयं दृष्टवन्तः तेन एतत् उदाहरणम् अनन्तात् बहुव्रीहेः इति तत्र बहुयज्वा बहुयज्वे इति एकं रूपं बहुयज्वा बहुयज्वानौ इति अपरं रूपं तत्र तदेव द्विवचनं द्विवचनस्य द्वय कारणं तत्र बहुयज्वा इति समानमस्ति बहुयज्वे इति एकत्र भवति द्विवचने अनन्तरं बहुयज्वानौ इति अपरस्मिन् पक्षे भवति इति तत्र पक्षद्वयं दर्शयितुं तत्र द्विवचनं द्वयं दत्तमस्ति बहुयज्वे इत्यपि रूपमस्ति बहुयज्वानौ इत्यपि रूपमस्ति इति तावत् एतस्य डाब् उभाभ्याम् अन्यतरस्याम् इति सूत्रस्य विवरणम् अत्र समाप्तम् बहुयज्वा बहुयज्य बहुयज्वानः इति एतावत्पर्यन्तं तस्य विवरणेन सह वयम् अग्रे गच्छामः अग्रिमं सूत्रम् अन उबधालोपिनो अन्यतरस्याम् इति सूत्रम् अन उबधालोपिनो अन्यतरस्याम् इति तत्र अग्रिमं सूत्रम् अनः अनः अन्नन्तात् बहुव्रीहेः इत्यर्थः अनः इत्युक्ते अन्नन्तात् बहुव्रीहेः इति उबधालोपिनः इति एकः शब्दः अपरः शब्दः अस्ति अन्यतरस्याम् इति अस्ति अपरः शब्दः अन्यतरस्याम् इति नीप् स्यात् तत्र एतत् पश्यामः अत्र एतत् सूत्रमस्ति अन उबधालोपिनः अन्यतरस्याम् इति तत्र बहुव्रीहेः इति तत्र अनुवर्तते बहुव्रीहेः इति अनुवर्तते बहुव्रीहेरूथसो ङीष् इति सूत्रमस्ति बहुव्रीहेरूथसो ङीष् इति सूत्रात् बहुव्रीहेः इति तत्र अनुवर्तते तत्र पुनः अनुपसर्जनात् इत्यपि अनुवर्तते अनुपसर्जनात् इति सूत्रमस्ति तद् वस्तुतः इतः पूर्वतनसूत्रमस्ति तत्र कारणं तत्र सूत्रसंख्या मध्ये किञ्चित् भेदः अस्ति मध्ये केचन कानिचन सूत्राणि सन्ति तद् तत्र उल्लिखितानि न सन्ति अनुपसर्जनात् इति तत्र सूत्रमस्ति कारणं वयम् इतः पूर्वं दृष्टवन्तः सूत्रसंख्या 4113 आसीत् तदनन्तरम् इदानीं 28 मध्ये वयं स्मः तन्मध्ये यानि सूत्राणि तद् अत्रत्य सन्दर्भानुसारम् अपेक्षितं स्यात् वैदिकं स्यात् तेन कारणेन अस्तु तत्र एवमस्ति अनः उबधालोपिनः अन्यतरस्याम् इति त्रिपदं सूत्रम् अनः इति पंचमी एकवचनम् उबधालोपिनः इति तत्र किमस्ति पंचमी एकवचनं तदनन्तरं पुनः अन्यतरस्याम् इति सप्तमी एकवचनं तत्र बहुव्रीहेः इति तत्र अस्ति अन्नन्तः यः बहुव्रीहिः अनन्तरं सः उबधालोपी अपि भवति तस्य उबधायाम् उबधालोपः अपि भवति तस्मात् प्रातिपदिकात् विकल्पेन ङीपु प्रत्ययः भवति इति नियमः तत्र विकल्पेन ङीपु प्रत्यय विधायकं सूत्रम् तत्र किमस्ति नियमाः के सन्ति अन्नन्त बहुव्रीहि शब्दः भवेत् अन्नन्तः भवेत् बहुव्रीहि अनन्तरं तस्य उबधालोपः भवति
यत्र उपधालोपः भवति तर्हि तादृश अन्नन्त बहुव्रीहि अनन्तरं तत्र उपधालोपः अपि जातः तादृशप्रातिपदिकात् स्त्रीत्वविवक्षायां विकल्पेन तत्र किं भवति ङीप् प्रत्ययः भवति ङीप् प्रत्ययः भवति ङीप् स्यात् पक्षे कारण तत्र डाप् अपि भवितुम् अर्हति ङीप् अपि भवितुम् अर्हति तयोः द्वयोः निषेधः अपि क्रियते पक्षे डाप् ङीप् निषेधो इति तत्र डाप् अपि न भवति ङीप् अपि न भवति पक्षे डाप् ङीप् निषेधौ तत्र किमस्ति तत्र डाप् उपाभ्याम् अन्यतरस्याम् इति डाप् भवितुम् अर्हति तस्य निषेधः तदनन्तरं पुनः अनो बहुव्रीहेः इति तत्र अस्ति ङीप् निषेधः तु अस्ति एव तत्र एतद्वयं तत्र भवति तर्हि तत्र किम् उदाहरणमस्ति पश्यतु सूत्रार्थः अन्नन्तो यः बहुव्रीहिः उपधालोपी तस्मात् अन्यतरस्यां ङीप् प्रत्ययः भवति ङीप् मुक्ते डाप् प्रतिषेधो भवतः इत्यपि उक्तं तत्र तर्हि तत्र अनुपधालोपिनः ङीप् अस्तु तत्र अन्नन्ताद् बहुव्रीहेः उपधालोपिनः वा ङीप् स्यात् इति कौमुदी अन्नन्ताद् बहुव्रीहेः उपधालोपिनः वा ङीप् स्यात् इति अस्ति पक्षे डाप् निषेधः इति तत्र अस्ति तत्र वयं पश्यामः अस्माकम् अत्र उदाहरणमस्ति तत्र किमस्ति तत्र इदानीं किं भवति एतस्य ङीप् विकल्पेन भवति डाप् अनन्तरं ङीप् निषेधः भवति तर्हि तेन किं भवति इत्युक्ते तस्य फलरूपेण त्रिप्रकारकरूपाणि भवन्ति ङीप् पक्षः ङीप् अभावपक्षः तत्र डाप् अनन्तरं ङीप् निषेधः यदि एवं तदेकैकं पश्यामः वयं बहुराजन् इति शब्दः बहुराजन् इति शब्दः तत्र अस्ति मूलशब्दः बहुराजन् बहवः राजानः यस्याः इति बहुव्रीहि समासे बहुराजन् इति शब्दः बहुराजन् इति शब्दात् तत्र किं भवति प्रथमं ङीप् पक्षं पश्यामः तत्र किमस्ति तत्र बहुराजन् इति शब्दात् उपधालोपी भवितुम् अर्हति एतत् उपधालोपी भवितुम् अर्हति तदस्मादेव उपधालोपिनः इति उक्तं तत्र उपधालोपिनः इति तत्र पश्यतु इदानीं प्रक्रियां दर्शयामि बहुराजन् इति शब्दः बहुराजन् इति शब्दः भवति अत्र बहुराजन् इति शब्दस्य उपधालोपः तु भवत्येव तेन बहु उपधालोपसम्भावना अस्ति इति कृत्वा अत्र ङीप् प्रत्ययः ङीप् प्रत्यये सति विकल्पेन ङीप् प्रत्ययः अहं पूर्णं न लिखितवान् ङीप् इत्युक्ते इ इति अनुबन्धलोपे ङीप् इति तत्र अस्ति बहुराजन् इ इति भवति तस्य बहुराजन् इ इति स्थिते भसप्ञा भवति तर्हि तत्र उपधालोपः भवति तस्य उपधालोपः भवति चेत् तत्र किं भवति तत्र उपधालोपः भवति चेत् किं कथं भवति किं भवति तत्र अल्लोपः भवति खलु अल्लोपो अनः अल्लोपः भवति तर्हि बहु न इ इति भवति राइट एवं भवति खलु तर्हि तत्र किमिति
स्तौष्टुनं स्तुतनं स्तुत्वं भवति। एवम् एवं स्तुत्वं भवति। तत्र बहुराज्ञ इति भवति, बहुराजन इति अस्ति, स्तोष्टुनाशुः इति तत्र स्तुत्वं भवति। तर्हि तत्र किं भवति? केवलं मम मुद्रणार्थं किञ्चित् ईषत् समयः आवश्यकः। रा ज इयं भवति खलु? एकक्षणम्। एवं भवति, रैट्। बहुराज्ञ इति भवति, मिलित्वा किं भवति? बहुराज्ञी बहुराज्ञी इति भवति, रैट्। इति भवति। तस्मात् सुप्रत्ययः भवति, सुप्रत्ययस्य तत्र लोपे बहुराज्ञी इति तत्र सिद्धरूपं भवति। एवं रूपं सिद्धं भवति। तत्र सुलोपः बहुराज्ञी इति सिद्धरूपं भवति। बहुराज्ञी, बहुराज्ञौ, बहुराज्ञः इति तत्र सिद्धरूपं भवति। तत्र ङीप् न भवति, तर्हि तत्र वैकल्पिकः डाप्। तत्र बहुराजा, बहुराजानौ इति रूपं भवति। तत्र वैकल्पिक ङीप् भवति चेत् तत्र कथं भवति? ङीप् न भवति चेत् बहुराजन् शब्दः, बहुराजन् शब्दात् डाप्, डाप् भवति चेत् बहुराजन् आ। तत्पूर्वं यदा वयं दृष्टवन्तः तद्वत् बहुयज्वा इति बहुराजा इति भवति। तत्र तत्र टिलोपः भवति। टिलोपः भवति चेत् किं भवति? बहुराज आ बहुराजा, बहुराजा इति एकं रूपं भवति। बहुराजा, बहुराजानौ, बहुराजा, बहुराजे, राजाः इति सिद्धं। बहुराजा, बहुराजे, बहुराजाः इति यदा रमाशब्दवत्। इदानीं तृतीयं नाम किमस्ति? डाप् अपि न भवति, ङीप् अपि न भवति, ङीप् निषेधः। तर्हि तत्र किं भवति? बहुराजन् सु उपधा दीर्घः, अनन्तरं सुलोपः, नकारलोपः, बहुराजा इति शब्दः भवति। राजन् शब्दवत्, राजन् शब्दवत्। तर्हि कथं सिद्धरूपं भवति? बहुराजा, बहुराजानौ, बहुराजानः इति सिद्धरूपं भवति। तर्हि आहत्य कति रूपाणि भवन्ति? एकं तु बहुराज्ञी इति रूपं भवति। बहुराज्ञी, बहुराज्ञौ, बहुराज्ञः इति एकं रूपं भवति। द्वितीयं रूपं किम् उक्तम्? बहुराजा, बहुराजे, बहुराजाः। बहुराजा, बहुराजा, बहुराजे, बहुराजाः। तृतीयमपि बहुराजा एव प्रथमा एकवचनं भवति, परन्तु अग्रे भेदः भवति। बहुराजानौ, बहुराजानः इति रूपत्रयम्। तर्हि तत्र वस्तुतः बहुराजा इत्यस्य द्विधा चलति। एकं तु रमाशब्दवत् चलति, अपरं तु राजन् शब्दवत् चलति। बहुराजा, बहुराजानौ, बहुराजानः इति भवति। अनन्तरं तत्र बहुराजा, बहुराजे, बहुराजाः इति चलति। इति एवं तावदेव वक्तव्यमस्ति। बहुराजा तदेव तत्र भवतां पुस्तके उदाहरणे तत्र एतत् सर्वं तत्र दत्तमस्ति। पश्यतु। बहुराज्ञी इति शब्दः, बहुराजा इति शब्दः तत्र प्रथम एकवचने तु एवमेवं भवति, बहुराज्ञी, बहुराजा इति द्विवारं भवति। परन्तु द्विवचने तस्य भेदं दर्शयितुमेव बहुराज्ञौ इति एकम् उदाहरणं, बहुराजे इति अपरम् उदाहरणं, बहुराजानौ इति तृतीयम् उदाहरणं। यदि तत् त्रयं भवति इति दर्शयितुं तत्र एतत् त्रयं दत्तमस्ति द्विवचनं।
एकवचने तु वयं जानीमः डाप् भवति चेदपि बहुराजा भवति, किमपि न भवति चेदपि बहुराजा भवति। तत्र तद् वयं जानीमः। तेन कारणेन तत्र प्रथम एकवचनं तु रूपद्वयमेव भवति, अस्ति रूपत्रयं, परन्तु द्वितीयं रूपं समानं भवति, परन्तु द्विवचने तु सः भेदः प्रत्यक्षः। बहुराज्ञौ इति अनन्तरं बहुराजे इति अनन्तरं बहुराजा। एतावत् पर्याप्तमिति मन्ये। अग्रे गच्छामः वयं। किञ्चित् दीर्घं सूत्रमस्ति अग्रिमम्, आनुषङ्गिकं सूत्रं सप्तमाध्यायस्य तृतीयपादस्य 44तमं सूत्रमस्ति। प्रकरणं भिन्नमस्ति। तत्र वस्तुतः स्त्रीप्रत्ययविधायकसूत्रं नास्ति, इकारविधायकं सूत्रमस्ति। इकारविधायकं सूत्रमस्ति। प्रत्ययस्थात् कात् पूर्वस्य आतः इदाप्यसुपः इति सूत्रम्। प्रत्ययस्थात् कात् पूर्वस्याद इदाप्यसुपः इति तत्र सूत्रमस्ति। एवं सूत्रस्य उच्चारणं पदच्छेदं पश्यामः। तत्र कानि पदानि सन्ति इति वयं पश्यामः। प्रत्ययस्थात् कात् पूर्वस्य अतः इत् आपि असुपः इति पदच्छेदः। प्रत्ययस्थात् कात् पूर्वस्य अतः इत् आपि असुपः इति तस्य पदच्छेदः। प्रत्ययस्थात् इति अस्ति, सप्तपदात्मकं सूत्रमस्ति। सप्तपदात्मकं सूत्रमस्ति एतत्। प्रत्ययस्थात् इति पंचमी एकवचनं विशेषणमस्ति। कस्य? कात् इत्यस्य विशेषणमस्ति। प्रत्ययस्थात् कात् इति अस्ति। कात् इत्यस्य तत्र पंचमी एकवचनं, तत्र अकारः उच्चारणार्थः। क इति केवलं व्यञ्जनमात्रं गृहीतव्यम्। क इति व्यञ्जनमात्रं गृहीतव्यम् इति। ककारः गृहीतः। ककारात् इत्यर्थः। कात् इत्युक्ते ककारात् इत्यर्थः। प्रत्यये वर्तमानात् ककारात् इत्यर्थः। प्रत्ययस्थात् कात् पूर्वस्य अतः अकारस्य इकारः स्यात्। तत्र स्पष्टः अस्ति, इकारविधायकं सूत्रं। कस्य इकारविधायकम्? अकारस्य स्थाने इकारः आदेशः भवति। अतः, अतः इति षष्ठी एकवचनम्, अकारस्य इत्यर्थः। तस्मात् किं भवति? तत्र कश्चन नियमः अस्ति। कुत्र भवति? प्रत्ययस्थात् कात् पूर्वस्य अकारस्य इकारादेशः स्यात्। किं परे अस्ति चेत्? आपि। आप परे अस्ति चेत् आपि। आप इत्युक्ते टाप डाप चाप, टापादि। आपि इत्युक्ते तत्र, परन्तु तत्र कश्चन एकः नियमः अस्ति। सः आप किं न भवति? सुपः परे न भवति, असुपः इति उक्तम्। तत्र प्रसज्य प्रतिषेधः। तत्र एवमस्ति, कात् इति निर्दिष्टमस्ति। तत्र केवलं व्यञ्जनमेव विवक्षितमस्ति, स्वरसहितः निर्दिष्टः अस्ति, परन्तु स्वरः तत्र स्वीकरणीयः न उच्चारणार्थं। क इति ककारः। असुपः इत्यत्र प्रसज्य प्रतिषेधः, न तु पर्युदासः। तस्मिन् विषये अधिकं विवरणं न करिष्यामि। असमर्थसमासः अस्ति सः। तत्र समासविषयः अस्ति तत्र किञ्चित्। अस्तु, नाम असुपः इत्युक्ते आप सुपः परे न भवति चेत् इत्यर्थः। आप प्रत्ययः सुपः परे न भवति चेत्
पूर्वोक्तम् आप इति उक्तम्, आप परे इत्युक्तं, सः आप सुपः परे न भवति चेत् तत्र प्रत्ययस्तात् कात् पूर्वस्य किं भवति, अकारस्य इकारादेशः भवति इति सूत्रार्थः। उदाहरणेन तद् इतोपि स्पष्टं भवति। तत्र प्रत्ययस्तात् इतोपि एकवारं सूत्रं पश्यामः, सूत्रार्थं पश्यामः वयं काशिकायां। प्रत्ययस्तात् ककारात् पूर्वस्य अकारस्य इकारादेशः भवति आपि परतः स चेदाप सुपः परो न भवति इति सूत्रार्थः काशिकायां। काशिकायाः सूत्रार्थः एवम् अस्ति। जटिलिका, मुण्डिका, कारिका इत्यादि उदाहरणानि अपि तत्र दत्तानि सन्ति। उदाहरणानि तु वयं सिद्धान्तकौमुदीतः एव पश्यामः। प्रत्ययस्तात् ककारात् पूर्वस्य अकारस्य इकारादेशः भवति आपि परतः सचेताप सुपः परो न भवति इति अस्ति। इति अत्र सूत्रार्थः। अत्र पश्यामः सिद्धान्तकौमुद्याम्। एवं सिद्धान्तकौमुद्याः अर्थः प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे स आप सुपः परो नो चेत् इति अस्ति। तत्र एवमस्ति। प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारादेशः स्यात् आपि परे स आप सुपः परो न स्यात् इति तत्र उक्तम्। तर्हि एतावत् विवरणं पर्याप्तं। तत्र प्रथम उदाहरणम् अस्ति। तत्र किम् अस्ति? प्रथमम् उदाहरणं सर्विका इति उदाहरणम् अस्ति। तत्र किं भवति? सर्विका इति रूपनिष्पत्ति प्रथमं कुर्मः वयं। मूलशब्दः कः? सर्वशब्दः। सर्वशब्दात् किं भवति? स्त्रीत्वविवक्षायां टाप् प्रत्ययः भवति। सर्वशब्दात् टाप् प्रत्ययः भवति स्त्रीत्वविवक्षायां। सर्व आ सवर्णदीर्घे तत्र किं भवति? सर्वा इति रूपं भवति। रैट्? तत्र किं भवति? तत्र पूर्वान्तवद्भावः भवति, तस्य दीर्घरूप एकादेशः अस्ति इति कृत्वा तत्र किमस्ति? तत्र अव्यय सर्वनाम्नाम् अकच् प्राक्तेः इति एकं सूत्रमस्ति। अकच् प्रत्ययः भवति। भवन्तः अचन्तपुल्लिङ्गप्रकरणे न सूत्रं तत्र न तद्धितेव आयाति। तद्धिते आगतं वा? कुत्रचित् अहं पाठितवान् इति स्मरामि। सूत्रं दर्शयामि। एतदस्ति सूत्रम्। अव्यय सर्वनाम्नाम् अकच् प्राक्तेः इति कश्चन नियमः। एतत् सूत्रं भवन्तः कदाचित् बहवः न जानन्ति। अहं जानामि, कारणं भवतां सर्वेषां तत् प्रकरणस्य अभ्यासः जातः वा इति अहं न जानामि। परन्तु अत्र नियमः अस्ति, अव्ययानाम् अनन्तरं सर्वनामशब्दानां तिङन्तानां च विषये प्राग्वीयेषु सत्यम् एतद् वयं तद्धितप्रकरणे पठितवन्तः। रैट्? प्राग्वीयेषु विषयेषु स्वार्थे कप्रत्ययस्य अपवादरूपेण अकच् प्रत्ययः भवति। टेः प्राक् भवति इति स्वार्थप्रत्ययः। तत्र अगच् इति स्थापयति चेत् तत्र सर्वशब्दः एव, सर्वशब्दस्य यः अर्थः भवति स एव सर्वकः अपि भवति। तत्र कोऽपि अर्थभेदः नास्ति। तर्हि अकच् इति प्रत्ययः भवति। तत्र अकच् प्रत्ययः भवति। अव्ययानां सर्वनामशब्दानां तिङन्तानां च विषये प्राग्वीयेषु विषयेषु स्वार्थे कप्रत्ययस्य स्थाने तत्र किं भवति इति
तत्र प्रागिवात् कः सर्वेभ्यः प्रातिपदिकेभ्यः औत्सर्गिकरूपेण कप् प्रत्ययः विहितः अस्ति। तस्य स्थाने तत्र किं भवति? अकच् इति प्रत्ययः भवति इति सामान्यरूपेण अर्थः ज्ञातव्यः। कारणम् इदानीम् एतस्य सूत्रस्य विस्तृतं विवरणम् इदानीं शक्यं न। यदा अहं पश्यामि, इतः पूर्वम् अहं तद्धितप्रकरणं पाठितवान् आसम्, सन्दर्भे एतस्मिन् विषये अहं विस्तृतं विवरणं कृतवान् आसम्। अव्ययानां सर्वनामशब्दानां तिङन्तानाम् इति प्रक्रियां केवलं दर्शयामि इदानीं। तर्हि अकच् इति प्रत्ययः भवति इति उक्तं। सर्वनामशब्दः अत्र विषयः। सर्वनामशब्दः अस्ति खलु, सर्वशब्दः सर्वनामशब्दः। तर्हि तस्मात् अकच् इति प्रत्ययः भवति। इदानीम् अस्माकं हस्ते सर्वा इति शब्दः अस्ति। सर्वा इति शब्दः तत्र पूर्वान्तवद्भावेन वयं सर्वशब्दः इत्येव वयं तत्र स्वीकुर्मः। तत्र सर्वा इति शब्दात् अकच् प्रत्ययः भवति। तर्हि अकच् प्रत्ययः कुत्र भवति? तेः प्राक् भवति। तेः प्राक् भवति। तत्र के वर्णाः भवन्ति? अत्र के वर्णाः भवन्ति? स, आ, र, व, आ। एतावन्तः वर्णाः सन्ति खलु? करेक्ट् अस्ति? एवम् एवं सर्वा इति भवति। तर्हि अहं बुद्ध्यां स्थापितवान्, कारणं तत्र प्राक्तेः इति दर्शयितुं। तर्हि टी नाम किमस्ति अत्र? अचो अन्त्यादि टी। टी इत्युक्ते आकारः। टी इत्युक्ते आकारः। तर्हि प्राक्तेः इति उक्तं। प्राक्तेः इत्युक्ते टेः पूर्वम् इति। तर्हि कुत्र भवति? क, र, व, क्षम्यताम्, आकारः गतः। तर्हि वकार उत्तरं भवति अकच्। सत्यम्? अकच् इति भवति। तत्र अकारः उच्चारणार्थः। तत्र अतः अक इति ककारान्त तत्र भवति। तत्र किं भवति? अक इति भवति खलु? आ क आ इति भवति। रैट्? तर्हि इदानीं किं रूपं जातं? तत्र सर्वका इति रूपं भवति। सर्वका इति रूपं भवति। सर्वका इति अस्ति। तर्हि सर्वका इति भवति चेत् एवमेवं भवतु। वयम् एवमेवम् अग्रे गच्छामः। इदानीं वयं पश्यामः, अयम् अकच् इति प्रत्ययः अस्ति। अकच् इति प्रत्ययः अस्ति। प्रत्यये ककारः अस्ति। प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारादेशः भवति। तर्हि प्रत्ययः अक्, प्रत्ययस्थककारः एषः ककारः, तस्मात् पूर्वं यः अकारः भवति तस्य अकारस्य स्थाने इकारादेशः भवति। किं परे? आपि। आपि इति उक्तम्। आप् परे। आप् परे अस्ति। पुनः इतोपि कश्चन नियमः अस्ति। सः आप सुपः परे न स्यात्। सुपः परे न स्यात्। तस्य किमर्थम् उक्तम् इति वयं तदनन्तरं चर्चां कुर्मः। तत्र तस्य दलप्रयोजनं वयं पश्यामः। असुपः इत्यस्य दलप्रयोजनं वयं पश्यामः। तत्र चिन्ता नास्ति, तद् वयं करिष्यामः। किञ्चित् दीर्घं सूत्रम् अस्ति एतत्। तर्हि इदानीं भवन्तः सर्वे ज्ञातवन्तः स्युः। इदानीं वयम् एकवारम् अस्माकं सूत्रार्थं स्मरामः, तदनन्तरं पुनः उदाहरणम् आगच्छामः। पश्यतु, प्रत्ययस्तात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आप् परे, स आप् सुपः परो न चेत् इति सूत्रार्थः। रैट्? तर्हि इदानीं वयम् उदाहरणं पश्यामः। प्रत्ययः अकच्, प्रत्ययस्थककारः क, तस्मात् पूर्वः अकारः, तस्य अकारस्य इकारः भवति आपि टाप् परि, तदनन्तरं तत् सुपः नास्ति।
तर्हि अत्र किं भवति इदानीं स अ र व किं भवति अत्र इ इति आदेशः राइट एवं भवति अकारस्य स्थाने इकारादेशः जातः तर्हि मिलित्वा किं भवति सर्विका इति रूपं भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य हल्ङ्यादि लोपे सर्विका इति रूपं भवति सर्विका इति रूपं भवति तत् प्रथमम् उदाहरणं तत्र दत्तमस्ति इतोपि एकम् उदाहरणं तत्र दत्तमस्ति कारिका इति उदाहरणं दत्तमस्ति तत्र कारिका इत्यपि एकम् उदाहरणमस्ति करोति इति कारिका करोति इति कारिका तत्र करोति इति कारिका इति तत्र एकम् उदाहरणमस्ति तस्यापि वयं पश्यामः कथं भवति कारिका इति शब्दस्य व्युत्पत्तिं वदतु कृ धातोः तत्र किं भवति नल्तृचौ इति बु तत्र भवति तदनन्तरं तत्र तस्य दर्शनीयं वा पूर्णं प्रत्ययः कः णुल्लिति णुल्लिति अहं केवलं तद् एतावदेव वदामि तस्य किं भवति अकादेशः अकादेशः अक आदेशः नित्यस्ति नित्यस्ति इति कृत्वा भवति तर्हि कारक इति भवति मिलित्वा कारक इति भवति कारक भवति राइट कारक भवति तस्मात् टाप् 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 इति आ तर्हि किं रूपं भवति कारका इति भवति कारका इति भवति तत्रापि वु इति प्रत्ययस्य स्थाने आगतः अक इति अस्ति तत् प्रत्ययवत् भवति तर्हि तत्रापि प्रत्ययस्थ ककारः अस्ति पूर्ववाक्यच् उदाहरणं दत्तम् अत्र भिन्नम् उदाहरणम् अस्ति तर्हि अत्रापि वयं पश्यामः का र क आ इति अस्ति अत्र पश्यतु क्षम्यताम् एकः अकारः आ क आ इति कारका इति भवति राइट अत्रापि समाना स्थितिः भवति प्रत्ययस्थ ककारः अस्ति प्रत्ययस्थ ककारः इति कृत्वा तत्र किं भवति प्रत्ययस्थ ककारात् पूर्वस्य अकारस्य इकारादेशः भवति चेत् का र इ क आ इति अकारस्य स्थाने इकारादेशः तर्हि मिलित्वा का इति भवति तस्मात् सुप्रत्ययस्य हल्ङ्यादिलोपे तत्र कारिका इति भवति कारिका इति राइट इति द्वितीयम् उदाहरणं तत्र प्रदर्शितं तत्र सर्विका अनन्तरं कारिका इति इदानीं वयम् अत्र किञ्चित् महान् अभ्यासः करणीयः भवति सर्वेषां पदानामपि पदप्रयोजनं तत्र प्रतिपादितमस्ति इति कृत्वा तत्र एकैकं दृष्ट्वा अस्माभिः गन्तव्यं भवति तत्र प्रथमम् अस्ति सूत्रे अकारस्य स्थाने इकारादेशः इति किमर्थम् उक्तः तत्र प्रत्युदाहरणानि द्रष्टव्यानि भवति
प्रत्युदाहरणानि द्रष्टव्यानि भवन्ति। तत्र प्रथमं किमस्ति? प्रत्युदाहरणं नौका। नौका इति प्रत्युदाहरणमस्ति। तत्र अकारस्य स्थाने इकारः इति किमर्थम् इति उक्तं तत्र। पश्यतु, तत्र वस्तुतः एवमस्ति। नौ इति शब्दः, नौ इति अस्ति, तस्मात् स्वार्थिकः कप् प्रत्ययः भवति, तस्मात् टाप् प्रत्ययः भवति। तर्हि तत्र किं रूपं भवति? एवं किं भवति? नौका। नौ औ क आ इति एवं भवति। एवं भवति, नौका इति अस्ति। नौका इत्येव लिखितवान् अहं, केवलं तद् भिन्नं भिन्नं लिखितवान्, तत् किञ्चित् अवगमनाय लिखितवान्, तावदेव। एवमस्ति, नौ इति अस्ति। नौ इत्यस्मात् स्वार्थे कप् प्रत्ययः, तस्मात् टाप् प्रत्ययः, तर्हि नौका इति रूपं भवति। नौका इति रूपं भवति। तदेव किञ्चित् विश्लेष्य विश्लेषणं कृत्वा लिखितवान्, तत्र न औ क आ इति। तत्र पश्यतु, यदि सूत्रे अकारस्य इकारादेशः भवति इति विशेषतया यदि न वदति, तर्हि अत्र किं भवति? ककारात् पूर्वस्य सर्वेषामपि स्वराणाम् इकारः भवति स्म। कारण तादृश भिन्न भिन्न सन्दर्भे ककारः भवति, प्रत्ययस्थः भवति। तर्हि अत्रापि किमस्ति? ककारः अस्ति, ककारात् पूर्वं तत्र औकारः अस्ति। यदि सूत्रे अकारस्य इकारादेशः यदि उल्लेखः न स्यात्, तर्हि अन्येषां स्वराणामपि इकारादेशः भवितुमर्हति स्म। तद् मा भवतु इति कृत्वा तत्र अन्यथा किं भवति स्म? अत्र औकारस्य स्थाने ककारः अस्ति, प्रत्ययः अस्ति, तदनन्तरं टाप् अस्ति, सर्वं एतत् सर्वं लक्षणानि सन्ति, तत्र निमित्तानि सन्ति। तर्हि औकारस्य स्थाने इकारादेशः भूत्वा नौका इति रूपं न भवति स्म, निका इति रूपं भवति स्म। तन्न भवतु इति कृत्वा अत्र सूत्रे अकारग्रहणं कृतमस्ति। तस्य अकारग्रहणस्य सः लाभः। तेन तत्र किं भवति? तत्र नौका इति रूपं भवति। नौका इति रूपं भवति। तर्हि तद् प्रथम दलप्रयोजनम् उक्तम्। द्वितीयं दलप्रयोजनं, सः ककारः कुत्र भवेत् इति नियमः अस्ति। कोऽपि ककारः भवति तत्र न भवति, प्रत्ययस्थात् कात् पूर्वस्य इति अस्ति। तर्हि किमर्थं प्रत्ययस्थात् इति प्रश्नः। तत्र ककारः कुत्रचित् भवति इति कृत्वा तस्य न भवति। सः ककारः प्रत्यये वर्तमानः भवेत्, अन्यत्र न भवति। तस्य प्रत्युदाहरणं दर्शयति। तत्र किमस्ति प्रत्युदाहरणं? किमस्ति? शका इति अस्ति खलु, शका, रैट्। पश्यतु, शका प्रत्ययस्तात् किं? शक्नोति इति शका इति अस्ति। शक्नोति इति शका। शक्ल शक्तौ इति धातु, शक्ल शक्तौ इति धातु अस्ति। शक्ल शक्तौ इति धातोः तत्र किं भवति? तत्र शकी सहोस्तेन शक इति भवति खलु। शक शक कुत्र भवति? पचादिगणे भवति। पचादिगणे भवति। नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति सूत्रं। नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति सूत्रेण तत्र अच् प्रत्ययः भवति। अच् प्रत्ययः भवति, तस्मात् टाप् प्रत्ययः भवति। तर्हि कथं भवति? शका इति भवति खलु। किं भवति? करेक्ट् अस्ति खलु? शका इति। यदि मम कुत्रचित् भ्रमः भवति चेत् भवन्तः तत् सूचयन्तु। आम्, शक्ल दीप्तौ इति धातु,
शक्लदीप्तौ इति धातोः पचाद्यच्च नन्दिग्रहि पचादिभ्यो लुणिन्यचः पचाद्यच्च सदैव अकारः तर्हि शक अ शक इति भवति शक इत्यस्माद् आ इति भवति तात् तर्हि शका इति अस्ति अत्र पश्यतु अत्र के वर्णाः सन्ति श अस्ति एकवारं विश्लेषणं कुर्मः श आ क अ अस्ति प्रत्यक्षं पश्यामः सर्वलक्षणानि भवन्ति अत्र पश्यतु अत्र ककारः अस्ति ककारात् पूर्वम् अकारः अस्ति ताप् अस्ति तर्हि किं भवितुमर्हति अत्र अकारस्य स्थाने इकारः भवितुम् अर्हति परन्तु अत्र निमित्तम् उक्तमस्ति सः ककारः प्रत्ययस्थः भवेत् अत्र प्रत्ययस्थः नास्ति ककारः अत्रत्य ककारः प्रकृतिस्थः अस्ति अत्रत्य ककारः प्रकृतौ अस्ति न तु प्रत्यये कारण शक इति प्रकृति शक इति प्रकृति अस्ति तेन कारणेन शक इति प्रकृति अस्ति इति कृत्वा तत्र किं भवति अत्र ककारः प्रत्ययस्थः ककारः न लभ्यते ज्ञातं खलु विषयः अवगतः वा अत्र अत्र यः ककारः अस्ति सः ककारः प्रत्ययस्थः ककारः नास्ति सः ककारः प्रकृतिस्थः ककारः पश्यतु प्रकृति अस्ति खलु शक प्रत्ययः नास्ति प्रत्ययः तु अत्र एकः प्रत्ययः अच् अस्ति अपरः प्रत्ययः टाप् अस्ति ककारः अत्र प्रत्ययस्थः नास्ति तस्माद् अत्र ककारात् पूर्वम् अकारस्य इकारः न भवति अन्यथा किं भवति स्म प्रत्ययस्थात् ककारात् इति यदि न वदति स्म तर्हि सर्वेभ्यः ककारेभ्यः इत्युक्ते प्रत्यये वर्तमान ककारात् अनन्तरं प्रकृतौ वर्तमानात् ककारात् च किं भवति स्म पूर्वस्य अकारस्य इकारादेशः भवति स्म तद् मा भवतु इति कृत्वा सूत्रे तत्र प्रत्ययस्थात् इति शब्दस्य प्रयोगः कृतः तेन अत्र अकारस्य इकारादेशः न भवति शका इत्येव रूपं भवति अन्यथा शिका इति भवति स्म इति द्वितीय पदस्य प्रयोजनम् अद्य किञ्चित् अग्रे अग्रे गतः वर्गः परन्तु तद् एवं तत्पूर्णं कनेक्षन् अन्यथा नष्टं भवति इति कृत्वा इदानीं वयम् अत्र समापयामः अन्येषां दलानां प्रयोजनं वयं श्वः पश्यामः शान्तिमन्त्रेण अलङ्कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित्